श्रीगणेशाय नमः श्रीसूर्यनारायणाय नमः अथ सूर्यस्तोत्र ध्यान ध्यायेत् सूर्यमनन्तशक्ति किरणं तेजोमयं भास्कर भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्कर आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूणामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम् श्रीसूर्याय नमः अथ स्तोत्र ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरस्य सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि मामि तम् कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसारभयनासनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेसाय नमो नमः अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः कमलासन देवेश कर्मसाक्षिन् नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टिप्रदायक इति श्रीसूर्यस्तोत्रां श्रीसूर्यार्पणमस्तु